नवदिल्ल्याम् अद्य प्रभृति वैश्विक बौद्ध शिखर सम्मेलनस्य आरम्भः। प्रधानमन्त्री नरेन्द्र मोदी शिखर सम्मेलनस्य एतस्य उद्घाटनं करिष्यति। प्रथमवारं सम्पूर्ण जगतः प्रमुखाः बौद्ध भिक्षवः भारतमागत्य सम्मेलने भागं गृह्णीयुः। अद्य कर्णाटक निर्वाचनार्थं नामांकनं कर्तुं अंतिम दिवसः अस्ति। विलंबेन रात्रौ कांग्रेस दल द्वारा स्वप्रत्याशिनां अंतिमा सूची प्रकाशिता। भाजपा कांग्रेस इत्येतयोः दलयोः विशेष प्रचारकाः अपि प्रचाराभियानार्थं सन्नद्धाः। कांग्रेस दल द्वारा तावत् सचिन पायलटतः दौर्यं स्थापितम् इति विशेषः। गृहमंत्री अमित शाहः अद्य नवदिल्ल्यां शंघाई सहयोग संघटनस्य सम्मेलने अध्यक्षतां करिष्यति। आपत्कालिक स्थितीनां उन्मूलनार्थं तन्निवारयितुं च विहितानां विधीयमानानां च उपायानां विषये अत्र भवेत् चर्चा। केषाञ्चन सदस्य देशानां नेतृभिः सह द्विपक्षस्तरीयं संवादमपि विधास्यति गृहमंत्री। ओडिशा बिहार पश्चिम बंगाल सहितेषु केषुचित् राज्येषु आगामि दिनद्वयं यावत् तापतरंगस्य संचेतना। दिल्ल्यां तावत् राष्ट्रिय राजधानी क्षेत्रे च कथञ्चित् शीतवायुना तप्ततापिभ्यः श्रान्तिः। अल्पी असि वृष्टिः अपि संभाविता अत्र। अद्य एतस्य वर्षस्य प्रथमं पूर्णसूर्यग्रहणं। परं भारतेन एतदृश्येत। ऑस्ट्रेलिया प्रशांत महासागर हिंद महासागर संबद्धेषु क्षेत्रेषु आंशिकरूपेण संभवेत् एतस्य दर्शनम्। अथ अद्य आईपीएल क्रिकेट प्रतियोगितायां पंजाब किंग्स रॉयल चैलेंजर्स बेंगलोर इत्येतयोः दलयोः मध्ये भवेत् स्पर्धा। नवदिल्ल्यां च दिल्ली कैपिटल्स कोलकाता नाइट राइडर्स इत्येतयोः दलयोः मध्ये अपि स्यात् संघट्टः। अभिवादे, अहमस्मि नारायण दत्त मिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य दिल्ल्यां प्रथमस्य वैश्विक बौद्ध शिखर सम्मेलनस्य उद्घाटनं करिष्यति। संस्कृति मन्त्रालयः अन्ताराष्ट्रिय बौद्ध परिसंघस्य सहयोगेन समायोज्यमानस्य एतस्य द्विदिवसीय शिखर सम्मेलनस्य अध्यक्षतां करिष्यति। एतस्मिन् सम्मेलने जगतः प्रतिष्ठिताः बौद्ध विद्वांसः धर्मानुयायिनः च सम्मिलिताः भविष्यन्ति। कार्यक्रमे त्रिंशत् देशानां प्रतिनिधयः सहभागं करिष्यन्ति, यस्मिन् एकसप्तत्यधिकैकशत संख्याकाः वैदेशिक प्रतिनिधयः, भारतीय बौद्ध संघटनस्य पञ्चाशदधिकैकशत संख्याकाः प्रतिनिधयः च सम्मिलिताः भविष्यन्ति। शिखर सम्मेलनस्य मुख्यमुद्देश्यं शाक्यमुनेः बुद्धस्य शिक्षासु ध्यान केन्द्रीकरणमस्ति, याभिः शिक्षाभिः वस्तुतः बौद्धधर्मं समृद्धिम् आप्नोति। वस्तुतः प्रथमवारं विभिन्न देशानां प्रमुखाः बौद्धभिक्षवः भारतम् आगमिष्यन्ति, शिखर सम्मेलने च सहभागं करिष्यन्ति। अत्र बौद्धदर्शनेन समकालिकाह्वानानां सम्मुखीकरणं कथं भवितुं शक्नोति इत्येतस्मिन् विषये अपि चर्चा स्यात्। एतत् वैश्विक शिखर सम्मेलनं भारते बौद्धधर्मस्य महत्वं पुनरपि प्रख्यापयिष्यति। नाम यथा विदितमेव यत् बौद्धधर्मस्य जन्म भारते एव जातम् इति। अद्य राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मू इत्येतस्याः हिमाचलप्रदेशयात्रायाः तृतीयं दिनमस्ति। राष्ट्रपतिः अद्य भारतीयोन्नताध्ययन संस्थानस्य भ्रमणं करिष्यति। पश्चात् सा राष्ट्रपतिनिवासे एट् होम् इत्यत्र स्वागत सत्कारं करिष्यति। एतेन सह अद्य प्रभृति राष्ट्रपतिनिवासः जनदर्शनार्थम् उद्घटितः भविष्यति। ह्यः तावत् भारतीय लेखा परीक्षा लेखा सेवा प्रशिक्षुअधिकारिभिः सह सम्मिल्य तान् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सम्बोधितवती अपि। कर्णाटक निर्वाचनार्थं नामांकनं कर्तुं अद्य अंतिम दिवसः अस्ति। एतन्मध्ये कांग्रेस दल द्वारा स्वप्रत्याशिनां अंतिमा सूची प्रकाशिता। कर्णाटक विधानसभा निर्वाचनेभ्यः कांग्रेस दलेन मुख्य प्रचारकाणां सूची प्रख्यापिता। सूच्यां दलाध्यक्षः मल्लिकार्जुन खड्गेः, यूपीए इत्येतस्याः संयुतेः अध्यक्षा सोनिया गांधी, राहुल गांधी, प्रियंका गांधी, राज्यप्रमुखः डीके शिवकुमारः, पूर्व मुख्यमंत्री सिद्धारमैयाः, जगदीश शेट्टारः, शशि थरूरः, अन्ये वरिष्ठ नेतारः च सम्मिलिताः सन्ति। यद्यपि एतस्यां सूच्यां राजस्थानस्य पूर्वोपमुख्यमन्त्रिणः
सचिन पायलट इत्येतस्य नामोल्लेखः नास्ति। ध्येयमस्ति एतत् यत् सचिन पायलट इत्येषः कांग्रेस दलस्य लोकप्रिय नेता अस्ति। विगत कतिपय विधानसभा निर्वाचनेषु सः कांग्रेस दलपक्षतः नैर्वाचनिक प्रचारं कृतवान् आसीत्, परं एतस्यां सूच्यां तस्य नाम नास्ति। सूत्रानुसारं अचिरमेव सचिन पायलट इत्येषः राजस्थानस्य गहलोत प्रशासनस्य विरुद्धं प्रदर्शनं कृतवान्, येन कांग्रेस दलेन तस्य नाम प्रचारकाणां सूचीतः बहिष्कृतमस्ति। तावत् भाजपा कांग्रेस इत्येतयोः दलयोः विशेष प्रचारकाः अपि प्रचाराभियानार्थं तत्र कर्णाटके सन्नद्धाः दृश्यन्ते। गृहमंत्री अमित शाहः अद्य नवदिल्ल्यां शंघाई सहयोग संघटनस्य सदस्य देशानां विभाग प्रमुखैः सह उपवेशनं विधास्यति। अत्र उपवेशने आपत्कालस्य निवारणं तदुन्मूलनं च इत्येतस्मिन् विषये चर्चा भविष्यति। अत्र संघटनस्य सदस्य देशानां प्रतिनिधयः स्वस्वक्षेत्रेषु बृहत् परिमाणस्य आपत्कालस्य विषये तेषां निवारणार्थं कृतानां उपायादीनां विषये च सूचनानां संविभागं करिष्यन्ति। गृहमंत्री शंघाई सहयोग संघटनस्य केषाञ्चन सदस्य देशानां नेतृभिः सह द्विपक्षस्तरीयं संवादमपि विधास्यति। राज्यानां केन्द्रशासित प्रदेशानां च मादक द्रव्य रोधि कार्यदल प्रमुखानां प्रथमे राष्ट्रिये सम्मेलने उद्घाटनं केन्द्रीय गृहमंत्री अमित शाहः कृतवान्। सः तत्र उपस्थितः आसीत्। तेन एतस्य सम्मेलनस्य उद्घाटनानन्तरम् उक्तं यत् मादक द्रव्य रोध्यभिकरणस्य वार्षिक प्रतिवेदन संयुतस्य विशेषांकस्य लोकार्पणं सर्वेभ्यः नितान्तम् उपयोगी स्यात् इति। केन्द्रीय गृहमंत्री उक्तवान् यत् मादक द्रव्य व्यापारिणां विरुद्धं काठोर्येण संविधानम् आचरणीयम् इति। ह्यस्तन केन्द्रीय मंत्रिमण्डलीये महत्वपूर्णे समुपवेशने द्वौ महत्वपूर्णौ निर्णयो गृहीतो। अवैधरूपेण चलचित्रयादीनां सामग्रीणां अध्यन्तरजालाद्युपक्रमेषु उपस्थापनम् अवरुद्धुं प्रावृट्सत्रे ऐषमः चलचित्रयाधिनियमेन सम्बद्धं विधेयकं प्रशासनं संसदि आनयति। अथ क्वांटम् इति प्रौद्योगिक्याधृताय आर्थिकविकासाय नाम कथमिव भारतम् एतस्मिन् क्षेत्रे अग्रणी राष्ट्रं भवेत्, तदर्थं राष्ट्रियस्तरीयस्य क्वांटम् इत्येतत् सम्बद्धस्य अभियानस्य अनुमोदनं प्रशासनेन कृतमस्ति। समग्रतः प्रौद्योगिकी क्षेत्रे भारतस्य सुदृढस्थित्यै केन्द्रीयमन्त्रिमण्डलीयौ एतौ द्वौ निर्णयौ एवं प्रामुख्यं भजतः। भारतीय सेनाध्यक्षाणां सम्मेलने त्रिदिवसेभ्यः शीर्षसैन्यनेतृत्वं वर्तमान सुरक्षा परिदृश्येषु बाह्यान्तरिकस्थितिषु अन्य विषयेषु च गंभीर मंथनं कृतवत्। सम्मेलने संघटनात्मक पुनर्निर्माणे प्रशासन मानव संसाधन प्रबंधन संबद्धेषु विषयेषु च चर्चा जाता। एतस्य सम्मेलनस्य अन्तिमे तृतीये हि दिवसे रक्षामंत्री राजनाथ सिंह सेनाध्यक्षान् संबोधितवान्। राजनाथ सिंह उक्तवान् यत् भारतीय सेना राष्ट्र निर्माणेन सह समग्र राष्ट्रिय विकासे महत्वपूर्ण भूमिकां निभालयति। तेन उक्तं यत् भविष्यत्काले अपरम्परागत युद्धानि पारंपरिक युद्धानां भागत्वेन भविष्यन्ति, अतः सेनाः स्वरणनीतौ एतस्य पक्षस्य अपि अवधानं कुर्युः। राजनाथ सिंहः भारतीय सेनायाः ऑपरेशन दोस्त इत्येतत् आपत् सहायताभियानम् अपि भृशं प्रशंसितवान्। सहैव रक्षामंत्री रोबोटिक्स वर्चुअल रियलिटी इत्येतस्याः कृत्रिम बुद्धिमत्ताधृत प्रदर्शन्याः अपि अवलोकनं कृतवान्। ओडिशा बिहार पश्चिम बंगाल सहितेषु केषुचित राज्येषु आगामि दिनद्वयं यावत् तापतरंगस्य संचेतना भारतीय ऋतुविज्ञान विभागेन प्रकाशिता अस्ति। तावत् दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च कथञ्चित् शीतवायुना तप्त तापेभ्यः शान्तिः लभ्येत, अल्पीयसि वृष्टिः अपि अत्र सम्भाव्येत। देशे कोरोना संक्रमणस्य वर्धमानानि प्रकरणानि आलक्ष्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रधानसचिवः डॉक्टर पीके मिश्रः एकं उच्चस्तरीय समीक्षोपवेशनं कृतवान्। उपवेशने देशस्य स्वास्थ्य व्यवस्थानां औषधीनां उपलब्धतायाः सूच्यौषधीकरण प्रयोगाभियानस्य च सर्वेक्षणम् अभवत्। प्रधानमन्त्रिणः प्रधानसचिवः संक्रमणस्य प्रकरणानि आलक्ष्य उपजनपदीय स्तरे पर्याप्त स्वास्थ्य व्यवस्थायाः आवश्यकतायां बलं प्रदत्तवान्। उपवेशने चर्चा जाता यत् यानि क्षेत्राणि कोरोना संक्रमणेन अधिक प्रभावितानि सन्ति तत्र पर्याप्तरूपेण परीक्षणम् अथ जीनोम सीक्वेंसिंग इत्येतच्च भवेत्। तेन अधिकारिणः निर्दिष्टाः यत् कोरोना संक्रमणम् अपाकर्तुं तन्नियन्त्रयितुं च सर्वाः सज्जताः भवेयुः।
गुजरातस्य जनजातीय विकास राज्यमंत्री कुबेर भाई डिंडोरा पर्यटन राज्यमंत्री मोलूभाई बेरा च सौराष्ट्र तमिल संगम कार्यक्रमस्य अंगत्वेन सोमनाथस्य यात्रां कृतवन्तौ। नेत्रद्वयं हस्तशिल्प प्रदर्शन्याः कला प्रदर्शन्याः विभिन्न कार्याणां च अवलोकनं कृतवत्। नेत्रद्वयेन पर्यटन विभाग द्वारा आयोजिते 5D वर्चुअल टूर इत्येतस्मिन् आभासीय भ्रमणे गुजरातस्य पर्यटन स्थलानां यथा पारंपरिक नगरस्य अहमदाबादस्य स्टैच्यू ऑफ यूनिटी इति स्मारकस्य नदाबेटस्य सूर्यमंदिर मोधेरायाः गिर वन्यजीवाभयारण्यस्य च अवलोकनं कृतम्। सौराष्ट्र तमिल संगम कार्यक्रमान्तर्गतं तमिल बन्धवः पौराणिक रूपेण महत्वपूर्ण स्थानानां भ्रमणं कृतवन्तः। अथ स्थानीय जनाः तमिल भाषायां पौराणिक ज्ञानं प्राप्तवन्तः। अपि च श्री सोमनाथ संस्कृत विश्वविद्यालय द्वारा एकं भारतं श्रेष्ठं भारतं वसुधैव कुटुम्बकम् इत्येतस्मिन् विषये संगोष्ठी आयोजिता। अद्य तावत् एतस्य वर्षस्य प्रथमं पूर्ण सूर्यग्रहणमस्ति, परं भारते न एतद्दृश्येत। ऑस्ट्रेलिया प्रशांत महासागर हिंद महासागर संबद्धेषु क्षेत्रेषु आंशिकरूपेण तावत् एतस्य दर्शनं संभवेत् एव। अद्य आईपीएल क्रिकेट प्रतियोगितायां पंजाब किंग्स रॉयल चैलेंजर्स बैंगलोर इत्येतयोः दलयोः मध्ये स्पर्धा भवेत्। नवदिल्ल्यां च दिल्ली कैपिटल्स कोलकाता नाइट राइडर्स इत्येतयोः दलयोः मध्ये अपि संघट्टः स्यात्। तावत् एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।